ॐ नमो भवेनातिभवे भवत्वर्यमां वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो कालाय नमो कलविकरणाय नमो बलाय नमो बलप्रमथनाय नमो मनोन्मनाय नमः क्षीरेण स्नपयामि सोमवृष्टियं भवावाचस्य संहते क्षीरेण स्नपयामि पञ्चकरिष्यम् ॐ धदिक्रामण्णो अकारिषं विष्णोरस्मस्य वाजिनः सुरभिनो मुखाकरत्र आयोगं शिफारिषद भग्नस्नपयामि धदिक्रावण्णो अकारिषं विष्णोरस्मस्य वाजिनः सुरभिनो मुखाकरत्र आयोगं शिफारिषद भग्नो भक्षवितो जोषि देवो वत्सवितो पवित्रेण चित्रेण तारतायत मधुक्षरन्ति सिन्धवः माध्वेन सन्तोषधीं मधुनक्तमथोषजे मधुनक्पार्थिवगं व्रजः मधुमान्नो वनस्पति मधुमागम् अस्तु अधाभ्यः माध्वीगाभो भवन्तु नः मधुना स्नपयामि जन्मने स्वादुमिन्द्राय सहवेतनाम्ने स्वादुमित्राय वरुणाय वायवे बृहस्पतये मधुमाघम् अस्तु अधाभ्यः या फलनीर्या अपलायाश्च पुष्पिणीः ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलैस्मिन् सन्निधिं कुरु आपोहिष्टमयो भुवः स्थानवोर्ध्य दधातन महेर्नाय यक्षस यो वष्टिवतमो रथः तस्य भाजयते उयतीर्व पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानानन्तरे कर्पूरमङ्गलनीराजनम् ॐ धाज्यं त्रिपश्चिमं योक्तं वन्दिनं योगिनं मया